श्रूयते वा? श्रूयते श्रूयते सर श्रूयते तत्र प्रामाण्यं स्वतो भवति इत्युक्तं। प्रामाण्यं स्वतो भवति इति कथम् इति चेत् तदर्थमिदं सर्वज्ञानानि अधिकृत्य चिन्त्यते। स्वतः प्रामाण्यं निरूपणीयं चेत् सर्वज्ञानानि अधिकृत्य प्रथमतः विचारः कर्तव्यः। कथं किं प्रामाण्यम् अप्रामाण्यं च उभयं स्वत एव अवगम्यते। प्रामाण्यम् अप्रामाण्यम् उभयमपि स्वत एव अवगम्यते इति। अथवा अन्यतरदपि स्वभावेन अनिरूपितं कारणगुण दोष प्रत्ययाभ्याम अवगम्यते। अथवा उभयमपि परतः अवगम्यते। नाम स्वभावेन अनिरूपितं स्वभावेन ज्ञानस्वभावेन प्रामाण्यम् अप्रामाण्यं वा अनिरूपितं भवति। ज्ञानस्वभावेन प्रामाण्यम् अप्रामाण्यं वा अनिरूपितं किं भवति? कारणगुणेन प्रामाण्यं निरूप्यते। कारण दोषप्रत्ययेन दोषज्ञानेन अप्रामाण्यं निरूप्यते। अथवा अन्यतरदपि स्वभावेन अनिरूपितं नाम अन्यतरदपि स्वभावेन अनिरूपितं नाम ज्ञानस्य कश्चन स्वभावः तेन स्वभावेन किं भवति? अन्यतरत् नाम प्रामाण्यम् अप्रामाण्यं वा निरूपितं भवति। ज्ञानं जातं चेत् प्रमात्वेनैव ज्ञायते इति नास्ति। ज्ञानं ज्ञायते, तस्य प्रमात्वमिति यः स्वभावः सः स्वभावः कारणगुणेन अनन्तरम् अनिवीयते। ज्ञानस्य अप्रमात्वं यः स्वभावः सः स्वभावः नाम अप्रमात्मकज्ञाने अप्रमात्वं स्वभावः। अप्रमात्वम् इति यः स्वभावः सः स्वभावः अनन्तरं ज्ञायते, दोषप्रत्ययेन ज्ञायते। इदं ज्ञानम् दोषजन्यत्वात् इति अनुमानेन ज्ञायते। आहोस्वित् अप्रामाण्यं स्वतः अवगम्यते। इदं बौद्धमतम्। अप्रमात्वं स्वतः अवगम्यते। प्रामाण्यं तु कारणगुणज्ञानात् संवादज्ञानात् अर्थक्रियाज्ञानात् वा अवधार्यते। प्रथमतः ज्ञानं जायते। ज्ञानं यदा अवगम्यते यदा ज्ञानं स्वप्रकाशम् इति बौद्धानां पक्षः। ज्ञानं यदा अवगम्यते तदानीम् अप्रमात्वम् अवगम्यते। ज्ञानस्य प्रामाण्यम् अवगन्तव्यं चेत् कारणगुणज्ञानम् अपेक्षितं, संवादज्ञानं वा अपेक्षितं, अर्थक्रियाज्ञानं वा अपेक्षितं। कोऽर्थः? कारणगुणज्ञानम् इति तु वयं जानीमः। प्रत्यक्षं जायते, प्रत्यक्षे तु विशेष्येण विशेषणवता समं सन्निकर्षः गुणः इति कारिकायाम् उक्तम्। विशेषण विशिष्ट विशेष्येण साकम् इन्द्रियस्य यः सन्निकर्षः सः सन्निकर्षः तत्र प्रत्यक्षे गुणः। एतादृशः गुणः वर्तते इति ज्ञायते चेत् प्रत्यक्षं भवति। क्षन्तव्यम्। एतादृशगुणः तत्र वर्तते इति ज्ञायते चेत् मम जातं प्रत्यक्षं प्रमा इति अवगम्यते। संवादः नाम इदानीं ज्ञानं जातम् इति मन्यताम्। ज्ञाने जाते तत्र संवादः भवति नाम अन्योपि वदति अत्र
घटः अस्ति इति वदति इदं संवादः संवादज्ञानम् अन्येषामपि एवं ज्ञानमस्ति पश्यतु अतः इदं ज्ञानं प्रत्यक्षम् इदं ज्ञानं प्रमा इति अनुमानं तृतीयं भवति अर्थक्रियाज्ञानम् अर्थक्रिया इति शब्दः अर्थक्रिया नाम फलम् अर्थक्रियाज्ञानं सफलत्वज्ञानं तेनापि तत्र जातं ज्ञानं प्रमा इति अवगम्यते इदं सर्वमपि अग्रे वक्ष्यते मया सामान्यतः उक्तमस्ति बौद्धानां मते प्राथमिकं ज्ञानं जातं चेत् अप्रमा इत्येव ज्ञायते ज्ञानं सप्रकाशं ज्ञानं यदा स्वविषयकं भवति तदानीम् अप्रमा इत्येव विषयीक्रियते तस्य ज्ञानस्य प्रामाण्यं वक्तव्यं चेत् अनुमानादिकम् अपेक्षितम् इति बौद्धमतं सिद्धान्तिनः मतं किं प्रामाण्यं स्वतः प्राप्तं प्रामाण्यं स्वप्रकाशं स्वत एव प्रामाण्यं ज्ञायते सत् अर्थ अन्यथात्व कारणदोष ज्ञानाभ्याम् अवगम्यमानेन अप्रामाण्येन अपोद्यते सर्वं ज्ञानं स्वतः एव प्रमाणं भवति नाम ज्ञानं यदा यदा गृह्यते तदानीं प्रमा इत्येव गृह्यते ज्ञानं जायते चेत् प्रमा रूपमेव जायते ज्ञानं गृह्यते चेत् प्रमा इत्येव गृह्यते प्रमा इत्येव गृह्यते अत्र किम् उच्यते प्रमा इत्येव गृह्यते परन्तु ज्ञाने अप्रामाण्यं ग्राह्यं चेत् कारणदोष ज्ञानेन अप्रामाण्यं गृह्यते अर्थ अन्यथात्वज्ञानेन अप्रामाण्यं गृह्यते पश्यतु इदं रजतम् इति ज्ञानं जायते तदनन्तरं इदं रजतमिति ज्ञानम् अप्रमा कुतः रजतत्वा भाववति रजतत्वप्रकारकम् इदं ज्ञानं रजतत्वा भाववति रजतत्वप्रकारकम् इति अनुमीयते कुतः शुक्तौ अरजते रजतत्वप्रकारकत्वात् रजत भिन्ने यतः रजतत्वम् अवगाहते इदं ज्ञानम् अतः इदं ज्ञानं रजतत्वाभाववति रजतत्वप्रकारकम् इदं ज्ञानम् अप्रमा इति अनुमातव्यं परन्तु अत्र कश्चन क्लेशः भवति साध्यं हेतुश्च एकमेव भवति अप्रमात्वं नाम रजतत्वाभाववति रजतत्वप्रकारकत्वम् इदं ज्ञानं रजतत्वाभाववति रजतत्वप्रकारकम् अरजते रजतत्वप्रकारकत्वात् इत्युक्तौ रजतत्वाभावति रजतत्वप्रकारकत्वात् इत्येव अर्थः हेतु साध्ययोः ऐक्यं भवति तर्हि किं कर्तव्यम् इति चेत् एवं वक्तव्यं लोके कथं वर्तते इति पश्यतु इदं रजतम् इति ज्ञानं भवति अनन्तरं नेदं रजतम् इति ज्ञानं भवति तेन ज्ञानेन जातेन पूर्वस्मिन् ज्ञाने अप्रमात्वं ज्ञायते इत्युच्यते तर्हि अनुमानं कथं स्यात् इदं रजतम् इति ज्ञानम् अप्रमा कुतः नेदं रजतम् इति बाधप्रतीतेः उत्पन्नत्वात् अनुमान सरणौ इदं रजतम् इति ज्ञानम् अप्रमा नेदं रजतम् इति बाधक प्रत्यय विशिष्टत्वात् इति अनुमानं तावदेव नेदं रजतम् इति बाधक प्रत्यय विशिष्टत्वात् इति वक्तव्यम् इदम् अर्थ अन्यथात्व ज्ञानं नेदं रजतम् इति ज्ञानं कारणदोष ज्ञानं प्रसिद्धम् इदं रजतम् इति ज्ञानम् अप्रमा कारणदोष जन्यत्वात् कस्यचित् इन्द्रिये दोषः वर्तते सः दोषः अनन्तरमेव ज्ञातः दोषो ज्ञातश्चेत् सः किं जानाति
एतावत्पर्यन्तं मया मम अक्षिणी दोषः आसीत् अतः मया अन्यथा गृहीतम् आसीत् वदति किल अत्र चिकित्सकस्य सविधे गत्वा कामलदोषः वा काचादोषः इत्यादि दोषाः वर्तन्ते तद्दोषपरिहारार्थम् अयं प्रयतते तद्दोषे सति एका रेखा द्वित्वेन ज्ञायते रेखाद्वयम् अस्ति इति ज्ञायते दोषे सति तथैव अनेन ज्ञातं भवति चिकित्सायां जातायां किं करोति अरे इयम् एकैव रेखा मया एतावत् कालपर्यन्तं वीथ्यां गच्छता रेखाद्वयमेव दृष्टमासीत् जानाति किल अस्तु एवञ्च कारणदोषजन्यत्वात् इदं ज्ञानम् अप्रमा इति अनुमानं भवितुमर्हति एवञ्च ज्ञानानां सर्वेषां स्वत एव प्रामाण्यम् अवगम्यते अवगम्यते इत्यस्य अर्थः ज्ञानं गृहीतं चेत् प्रमायितेव गृह्यते इदमेव स्वतः प्रामाण्यग्रहः परन्तु अप्रामाण्यं ग्राह्यं चेत् अनुमानम् अपेक्षितम् इदं तु मीमांसकमतम् तत्र सर्वकारणानां स्वकार्यशक्तेः स्वाभाविकत्वात् उभयमपि ज्ञानस्य स्वरसादेव अवगम्यते इति केचित् तत्र सांख्याः वदन्ति सर्वेषां कारणानां स्वकार्यशक्तिः स्वाभाविकी ज्ञानम् इति कार्यं ज्ञानस्य कारणानि बहूनि सन्ति कारणकूटस्य सामग्री इति नाम तया सामग्र्या कार्याणि जायन्ते तया सामग्र्या कार्याणि जायन्ते तत्र सामग्र्यां यानि कारणानि वर्तन्ते तेषां कारणानां स्वकार्यशक्तिः स्वाभाविकी वर्तते स्वाभाविकी नाम प्रमां वा अप्रमां वा सामग्री जनयति कारणानां सामग्री घटकानां कारणानां प्रमाजनकत्वम् अप्रमाजनकत्वं वा स्वभावः तेन किं भवति उभयमपि ज्ञानस्य स्वरसादेव अवगम्यते एवञ्च ज्ञानं गृह्यते चेत् प्रमात्वमपि गृह्यते अप्रमात्वमपि गृह्यते प्रमात्मकज्ञानं चेत् प्रमात्वं गृह्यते अप्रमात्मकज्ञानं चेत् अप्रमात्वं गृह्यते तदर्थं प्रतीक्षा नास्ति परतः प्रामाण्यं नास्ति ज्ञानं गृह्यते चेत् प्रमात्वेन गृह्यते अप्रमात्वेन गृह्यते इति तत्र सर्वकारणानां स्वकार्यशक्तेः स्वाभाविकत्वात् उभयमपि ज्ञानस्य स्वरसादेव अवगम्यते इति केचित् तदा युक्तं न हि ज्ञानं स्वविषयस्य तथात्वम् अतथात्वञ्च युगपच्छक्नोति वेदयितुं विरोधात् पश्यतु ज्ञानं कार्यं कारणानां तज्जननस्वभावः वर्तते उदाहरणं वदामि वा घटः कार्यं दण्डचक्रादीनां घटजननशक्तिः वर्तते दण्डचक्रकपालादीनां घटजननशक्तिः वर्तते अनया शक्त्या घटो जायते तत्र घटस्य घटत्वं स्वभावः घटः अवगम्यते चेत् घट इत्येव अवगम्यते न पट इति अवगम्यते यतः घटत्वं घटस्य स्वभावश्चेत् घट इत्येव अवगम्यते एवमेव ज्ञानं चेत् प्रमा भवति अप्रमा वा भवति प्रमात्वम् अप्रमात्वं च ज्ञानस्य स्वभावः प्रमात्वम् अप्रमात्वं च ज्ञानस्य स्वभावः तर्हि ज्ञानं जायते चेत् प्रमैव जायते अप्रमैव जायते अप्रमा वा जायते ज्ञानं यदा गृह्यते प्रमेत्येव गृह्यते अप्रमेत्येव गृह्यते इति सांख्यानां मतं भवन्तः जानन्ति अभिव्यक्तिवादः इति नाम इदं प्रमात्वम् अप्रमात्वं वा कारणवशात् भवति नाम प्रमात्वम् अप्रमात्वं च ज्ञाने कारणवशात् जायमानं सहैव जायते जातं प्रमात्वेनैव जायते अप्रमात्वेन जायते ज्ञायते चेत् सहैव ज्ञायते अत्र
स्वतः सर्व प्रमाणानां प्रामाण्यमिति मन्यता न हि स्वतः असती शक्तिः इति श्लोकः। न हि स्वतो सती शक्तिः उपरि न स्मर्यते। विषयः अयं भवति स्वतः सर्व प्रमाणानां प्रामाण्यम् इति गम्यताम्। स्वतः असती शक्तिः अन्येन उत्पादयितुं न शक्यते। तत्र कदापि सिकतासु तैलं भवति वा? सिकतासु तैलं न भवति। तथा च तत्र स्वतः अविद्यमाना शक्तिः अन्येन उत्पादयितुं न शक्यते। प्रमात्वम् अप्रमात्वं च ज्ञानस्य स्वाभाविको धर्मः। स्वाभाविकः धर्मश्चेत् यदा ज्ञानं गृह्यते स्वाभाविक धर्मश्च गृह्यते इति तदयुक्तम् इति। तत्र किं नाम प्रमात्वं खण्डयति। किं नाम प्रमात्वं, किं नाम अप्रमात्वम् इति विचारः। यथार्थत्वं प्रमात्वम्, अयथार्थत्वं अप्रमात्वं। किं नाम यथार्थत्वं? यथा अर्थो भवति तथात्वं। यथा अर्थो भवति तथा। तत्र यथा शब्दस्य सादृश्यम् इति अर्थः। सादृश्यम् इति अर्थः। एवम् अन्येपि अर्थाः उक्ताः। तत्र इदानीम् अस्माभिः तत्र प्रकृते ज्ञातव्यः अंशः अर्थ तथात्वम् इति प्रमात्वं। यथार्थत्वम् इत्यस्य अयं परिष्कारः। अर्थ तथात्वम्, अर्थ अतथात्वम् अप्रमात्वं। सुलभतया वदामश्चेत् यथा ज्ञानं भवति तथा अर्थः भवेत्। अस्माभिः इदं रजतम् इति ज्ञायते, रजताकारेण ज्ञायते, अर्थस्तु शुक्त्यात्मना वर्तते चेत् अर्थ तथात्वं न अवगम्यते किल। एवञ्च स्वविषयस्य तथात्वम् अतथात्वम् इति परस्पर विरुद्धम्। एतदुभयं युगपत् ज्ञातुं न शक्यते विरोधात्। युगपत् इति तेन नोक्तं खलु। अनन्तरं वक्ष्यते। प्रथमतः उच्यते युगपत् प्रमात्वम् अप्रमात्वं च गृह्यते चेत् विरोधः। अनन्तरं वदति अथ कापि ज्ञानव्यक्तिः स्वप्रामाण्यं स्वतो बोधयति कापि अप्रामाण्यम् इति उच्यते। भवदुक्तमेव। एका ज्ञानव्यक्तिः स्वगतं प्रामाण्यं स्वतो बोधयति। स्वतो बोधयति नाम स्वस्य ज्ञानं यदा भवति तदानीं स्वगतं प्रामाण्यं बोध्यते इत्यर्थः। स्वगत प्रामाण्य बोधने उपकारकं भवति। कापि अप्रामाण्यम् इति उच्यते तथा नास्ति। कापि ज्ञानव्यक्तिः अप्रामाण्यं बोधयति इति यदि उच्यते तथापि न युक्तं। तथा सत्यपि इदम् अयुक्तं वर्तते। कारणान्तर निरपेक्षस्य ज्ञानस्य इदानीं विरोधः नास्ति। एकस्मिन् ज्ञाने प्रमात्वं स्वतो वेद्यते, एकस्मिन् ज्ञाने अप्रमात्वं स्वतो वेद्यते। को विरोधः चेत् तत्र वदति ज्ञानं चेत् प्रमा भवति, ज्ञानं चेत् अप्रमा भवति इति किल भवतां मतं। तर्हि अस्माकं भाट्टानां मते ज्ञानस्य प्रमात्वं स्वतो वेद्यं। ज्ञानं जायते प्रमैव जायते। ज्ञानं वेद्यते चेत् प्रमैव वेद्यते। तस्य अप्रमात्वं वेदनीयं चेत्, अप्रमात्वं ज्ञातव्यं चेत् अपेक्षा वर्तते। प्रमाणान्तरापेक्षा, अनुमानस्य अपेक्षा वर्तते इति अस्माकं मतं। परन्तु भवतां मते सर्वेषां ज्ञानानां प्रामाण्यम् अप्रामाण्यं च स्वतो वेद्यम् इति स्वीक्रियते। तर्हि कारणान्तरं किमपि नापेक्षितं। कारणान्तर निरपेक्षस्य ज्ञानस्यैव उपलम्भहेतुत्वे। नाम ज्ञानं भवति अतः अप्रमा, ज्ञानं भवति अतः प्रमा इत्युक्तौ
कस्मिन् ज्ञाने प्रमात्वम् अस्ति कस्मिन् ज्ञाने अप्रमात्वम् अस्ति इति भवता कथं विवेक्तुं शक्यते। अतः अतः किं कर्तव्यम् इति चेत् स्वस्वभावेन प्रमात्वम् अप्रमात्वं वा निरूपयितुं न शक्यते। ज्ञानं ज्ञानं जातं चेत् प्रमेव जायते, ज्ञानं जातं चेत् अप्रमेव जायते, ज्ञायते च तथैव, ज्ञायते च तथैव इति चेत् एताः क्लेशः भवति, प्रमा अप्रमा व्यवस्था न भवति। अत्र विविच्य कथने को लाभः चेत् जायते ज्ञायते इति, जायते चेत् ज्ञायते एव। तद् उत्पत्तौ स्वतस्त्वं ज्ञप्तौ स्वतस्त्वम् इति पक्षद्वयम् अस्ति किल। तद्विषये अहम् अनन्तरम् आगच्छामि। सिद्धान्त यतः तन् मनसि निधाय एव मया प्रयोगः कर्तव्यः किल, अतः मया सर्वदा एवम् उच्यते। अयं तु ग्रन्थकारः ज्ञप्तिविषये वदति, ज्ञप्तिविषये वदति। अहं तु वास्तविकस्वरूपम् अनन्तरं वदामि। तत्र एकं भवति, कारणदोषज्ञानेन प्रमात्वं निरूपणीयं, कारणगुणज्ञानेन प्रमात्वं निरूपणीयं, कारणदोषज्ञानेन अप्रमात्वं निरूपणीयम्। अयं बौद्धपक्षः। नाम प्रमात्वम् अप्रमात्वम् उभयमपि परतः, प्रमात्वम् अप्रमात्वम् उभयमपि परतः इति बौद्धानां वादः। बौद्धानां वादः तदपि अपेशलम्। अपेशलं नाम किम् उच्यते? पेशलं नाम असुन्दरम्, अपेशलम् असुन्दरम्। एवं हि गुणदोषावधारणात् प्राक् अन्यतरेणापि आकारेण अर्थम् अनवगमयद् विज्ञानं निस्वभावं स्यात्। तर्हि पृच्छति, प्रमात्वम् अप्रमात्वञ्च परतः एव अवगम्यते, परतः नाम प्रमाणान्तरेण अवगम्यते इति भवान् यदि वदति तर्हि पश्यतु, ज्ञानं जातं, गुणज्ञानं न जातं, दोषज्ञानमपि न जातं। ताभ्यां हि प्रमात्व अप्रमात्वे निरूपणीये, परन्तु इदं द्वयं न ज्ञातं। तदानीम् अन्यतरेणापि आकारेण अर्थम् अनवगमयद् विज्ञानं। तर्हि इदं ज्ञानं जातं किल, प्रमात्वेनापि स्वं न अवगमयति, अप्रमात्वेनापि स्वं नावगमयति। तर्हि ज्ञानं कथं भवति? निस्वभावं भवति। निस्वभावं, प्रमात्वस्वभावं नास्ति, अप्रमात्वस्वभावमपि नास्ति, निस्वभावं भवति। गुणदोष अवधारणात् प्राक् अन्यतरेणापि आकारेण अर्थम् अनवगमयद् विज्ञानं निस्वभावम् इति। तस्माद् अप्रामाण्यं स्वतः, प्रामाण्यं तु संवादज्ञानादिभिरित्यतेव। अतः बौद्धः वदति अप्रामाण्यं स्वतः एव भवतु। ज्ञानं जातं चेत् अप्रमैव जायते, ज्ञायते चेत् अप्रमेत्येव ज्ञायते। प्रामाण्यं ज्ञातव्यं चेत् संवादज्ञानादिकम् अपेक्षितं। तत्र इदानीं बौद्धमतं द्रष्टव्यं। बौद्धमतं पूर्वपक्षे अनुगुणं वर्तते। यतः वेदानाम् अप्रामाण्यं स्वतः प्राप्तं। वेदानाम् अप्रामाण्यम् इत्यस्य कोऽर्थः? वेदोत्थं यद् ज्ञानं तत् अप्रमा भवति, वेदोत्थं ज्ञानम् अप्रमा भवति इति स्वतः प्राप्तं। तथा हि न ज्ञानम् उत्पन्नम् इत्येतावता अर्थतथात्व अवधारणं युक्तं। ज्ञानम् उत्पन्नम् इत्येतावता अर्थतथात्वावधारणं युक्तम्। अर्थतथात्वम् अवधारयितुं न शक्यते। ज्ञानं जातं सत्यं, ज्ञानस्य ज्ञानं जातम् इत्यतः अर्थतथात्वं, यथार्थत्वं, प्रमात्वम् अस्माभिः अवधारयितुं न शक्यते। व्यभिचारात् न हि सर्वाणि ज्ञानानि अर्थतथात्ववन्ति। इदं रजतम् इत्यादीनि ज्ञानानि सन्ति। अनिश्चयाच्च ज्ञानमेव जातम्, इदं ज्ञानं यथार्थमिति न ज्ञातम्। तस्मिन् समये अप्रामाण्यमेव तस्यां वेलायां प्राप्तं। सः अत्र मतं जागरूकतया द्रष्टव्यं। ज्ञानं जातम् इत्येतावता, नाम मम ज्ञानं जातम् इति मया ज्ञायते, मम ज्ञानं जातम् इति मया ज्ञायते। ज्ञानविषयकं ज्ञानं जातं, ज्ञानविषयकं ज्ञानं जातम् इत्यतः अर्थतथात्वं मया ज्ञातुं न शक्यते।
यतः व्यभिचारः वर्तते निश्चयोऽपि नास्ति निश्चयः कुतः नास्ति निश्चायकं नास्ति निश्चायकं निश्चय हेतु कश्चन अपेक्षितः मास्तु स्वारस्यं वदामि वा अत्र अप्रामाण्यमेव तस्यां वेलायां प्राप्तं तत्रैव क्लेशः अरे प्रामाण्यं तु न ज्ञातं भवतु अप्रामाण्यं ज्ञातं वा चेत् तस्य अभिप्रायः प्रामाण्यं नास्ति इति ज्ञातं प्रामाण्यं न ज्ञातं तर्हि प्रामाण्यं नास्ति इति ज्ञातम् अप्रामाण्यमेव तस्यां वेलायां प्राप्तम् अनन्तरं पश्चात् कारणगुण ज्ञानात् संवाद ज्ञानात् अर्थक्रिया ज्ञानाद्वा आचार्य प्रामाण्यं न ज्ञातुं सत्यं प्रामाण्यं नास्ति इति कथं ज्ञातम् आचार्य घटो न ज्ञातः तावता घटो नास्ति इति ज्ञातम् इति वक्तुं शक्यते अत्र पंक्तिः कथमस्ति अप्रामाण्यमेव तस्यां वेलायां प्राप्तम् इत्यस्ति परिशेषात् प्रामाण्यं तु व्यभिचारग्रस्तं न निश्चीयते तर्हि परिशेषात् इदं ज्ञानम् अप्रमा इति पर्यवसितम् अप्रमा इति तत्र संशयेपि पर्यवसितुं शक्यते खलु संशयस्तु कदा भवति उभयोरपि हेतुः अस्ति चेत् संशयः भवति अप्रामाण्य हेतुरस्ति वा इदानीम् अप्रामाण्य हेतुर्नास्ति किल प्रामाण्येपि हेतुर्नास्ति अप्रामाण्येपि हेतुर्नास्ति वा सत्यं प्रामाण्येपि हेतुर्नास्ति अप्रामाण्येपि हेतुर्नास्ति प्रामाण्यं नास्ति अतः मया सावधानम् उक्तं प्रामाण्यं नास्ति चेत् परिशेषात् अप्रामाण्यं भवति प्रामाण्यं नास्ति इति न वक्तुं शक्यते खलु आचार्य प्रामाण्यं न ज्ञातं नास्ति इति न ज्ञातं नाम तस्यां दशायां प्रामाण्य ज्ञानं नास्ति इत्यर्थः इदं तु अप्रमा इति न वदामः वयं प्रामाण्यं नास्ति इति न वदामः प्रामाण्यं नास्ति इति मम ज्ञानं नास्ति तर्हि भेदः ज्ञातव्यः मम प्रामाण्यं नास्ति अस्मिन् ज्ञाने इति ज्ञानं नास्ति परन्तु प्रामाण्यम् अस्ति इति ज्ञानं नास्ति प्रामाण्यम् अस्ति इति ज्ञानं नास्ति नास्ति इत्यपि ज्ञानं नास्ति इति ज्ञानं नास्ति चेत् इदं ज्ञानं परिशेषात् अप्रमा इति पर्यवसितम् परिशेषात् अप्रामाण्यं कथं पर्यवसितं भवति आचार्य प्रामाण्यम् अप्रामाण्योर् मध्ये अन्या कोटिका वर्तते अप्रामाण्य निश्चये तावत् कारणं नास्ति खलु आचार्य कारणं मास्तु प्रामाण्य निश्चये कारणं नास्ति चेत् अप्रमा इति तेन ज्ञातव्यं वर्तते इदं प्रमाणः इदं ज्ञानं प्रमाण किमपि वक्तव्यं किल भवद्भिरेव उक्तं किल ज्ञानं निस्वभावं भविष्यति इति कश्चन स्वभावः वक्तव्यः प्रमा इति न ज्ञातं तर्हि इदं प्रमाण इति ज्ञातम् अतः मया पुनः पुनः उच्यते न प्रामाण्यम् अप्रामाण्यम् इति तदभावति तत्प्रकारकत्वम् इति नोच्यते इदं प्रमा न इति ज्ञातम् अनन्तरं किं करोति परिशेषात् ज्ञातं न निश्चितं पश्यतु न निश्चितं इदं प्रमा न इति ज्ञातम् अनन्तरम् अयं प्रयतते प्रमाणान्तरेण कारणगुणज्ञानेन संवादज्ञानेन अर्थक्रियाज्ञानेन वा प्रामाण्यज्ञानं भवति अनुमानरूपं प्रामाण्य अवगमात् अपोद्यते पूर्वम् अवगतम् अप्रामाण्यम् अपोद्यते लोके एवं भवति भो कश्चन जनः दृश्यते सा तु तस्य किमपि वैशिष्ट्यं तस्य किमपि योग्यता न ज्ञायते एवं तु कश्चन तत्र विद्वान् न इति प्रथमतः ज्ञायते विद्वान् इति न ज्ञातं विद्वान् न इति ज्ञातम् अनन्तरं तस्य व्यवहारादिना अयं विद्वान् इति ज्ञायते किल तद्वत् शब्दे च आप्तप्रणीतत्वं गुणः शब्दस्थले आप्तप्रणीतत्वं गुणः सत्यं वा न वा न च वेदे तत् अस्ति आप्तप्रणीतत्वम् अस्ति अपौरुषेयत्व अभ्युपगमात् वनस्पतयः सत्रमासत शृणोतग्रावाणः वनस्पतयः सत्रमासत गावो वा एतत् सत्रमासत इत्यादि वाक्यानि सन्ति वनस्पतयः सत्रमासत इत्यस्ति तत्र वनस्पतीनां सत्रकरणं कथं भवति उन्मत्त प्रलपित कल्पितत्व तत्र वनस्पतयः अन्ये वृक्षाः
तयोः वृक्षसमूहयोः कश्चन भेदः वर्तते। तत्र किं भवति, पुष्पेभ्यः यत्र फलं भवति ते वृक्षाः अन्ये, पुष्पं विना फलं जनयन्ति ते वृक्षाः वनस्पतयः इति उच्यते इति मन्ये। तद्विषये मम निर्भरः नास्ति, परन्तु अस्तु, वनस्पतयः सत्रमासता इति, गावो वा एतत् सत्रमासता इत्यस्ति। उन्मत्तप्रलपितं शृणोत ग्रावाणः, वेदः वदति हे ग्रावाणः यूयं शृणोत तावता न तुष्यति विदुषो नु इति वदति। भवन्तः विद्वांसः किल इत्यपि वदति। अप्रत्ययितर प्रणीतत्वात् अप्रामाण्यमेव वेदानां, न केवलं तत्र वेदस्य अप्रामाण्यकथने सौलभ्यं वर्तते। सामान्यतः कश्चन जनः वर्तते, सः कदाचित् तत्र विश्वसनीयः, कदाचित् विश्वसनीयः न भवति। अयं तु वेदकर्ता अप्रत्ययिततरः, तेन प्रणीतः अयं वेदः अप्रमाणमेव भवति इति बौद्धानां पूर्वपक्षः। तत्र वदति परापेक्षं प्रमाणत्वं नात्मानं लभते क्वचित्, मूलोच्छेदकरं पक्षं को हि नामाध्यवस्यति। तत्र परापेक्षं प्रमाणत्वं नात्मानं लभते क्वचित्। प्रमाणत्वं प्रमात्वं प्रामाण्यं तत् परापेक्षं न भवति, आत्मानं लभते न क्वचित्। तादृश प्रामाण्यं नास्त्येव। आत्मानं लभते नाम तादृश प्रामाण्यं नास्त्येव। मूलोच्छेदकरं पक्षं को हि नाम अध्यवस्यति। तत्र कोऽपि जनः मूलोच्छेदकरं पक्षं तत्र निश्चिनोति वा? तत्र कश्चन सिद्धान्तम् आरभते, सिद्धान्तम् उपपादयितुम् आरभते, कश्चन विशिष्टाद्वैती भवतु, सिद्धान्तम् आरभते, जगतः ब्रह्मणश्च शरीरी भावः एव नास्ति इति आरभते चेत् तर्हि तदनन्तरं तेन स्वसिद्धान्तः कथम् उपपादयितुं शक्यते? मूलसिद्धान्तः अयमेव किल। अद्वैती कश्चन वर्तते, सः वदति माया नास्ति, तत्र ब्रह्म सत्यं स्वीक्रियते परन्तु माया न स्वीक्रियते इति चेत् तत्र जगतः मिथ्यात्वं तेन उपपादयितुं न शक्यते। मूलोच्छेदकरं पक्षं को हि नाम अध्यवस्यति इति। यदि हि सर्वमेव ज्ञानं स्वविषय तथात्व अवधारणे स्वयं असमर्थं विज्ञानान्तरम् अपेक्षेत, ततः कारणगुणसंवादात् अर्थक्रिया ज्ञानान्यपि स्वविषयभूत गुणाद्यवधारणे परम अपेक्षेरन् अपरमपि तथेति न कश्चित् अर्थः जन्मसहस्रेणापि अध्यवसीयेति इति प्रामाण्यमेव उत्सीदेत्। तदेव मूलोच्छेदकरः पक्षः। प्रामाण्यमेव कुत्रापि वक्तुं न शक्यते। कथं? सर्वमेव ज्ञानं स्वविषय तथात्व अवधारणे प्रमात्व अवधारणे स्वयं असमर्थं विज्ञानान्तरम् अपेक्षते। तर्हि विज्ञानान्तरम् अपेक्षते। विज्ञानान्तरम् अपेक्षते चेत् किं तद् विज्ञानं? तत्र फलमुखी अनवस्था, कारणमुखी अनवस्था, अनुमितिम् अपेक्षते इति मन्यताम्। सा तस्याः अनुमितेः प्रमात्व अवधारणार्थम् अन्या अनुमितिः अपेक्षिता। फलमुखी अनवस्था, कारणमुखी अनवस्था का भवति? पश्यतु, कारणगुणज्ञानं, संवादज्ञानं, अर्थक्रियाज्ञानं तेन अनुमितिर्भवति इत्युच्यते। तेष्वपि ज्ञानेषु हेतुज्ञानेष्वपि प्रमात्वनिश्चयः अपेक्षितः किल। तदर्थं हेत्वन्तरज्ञानानि अपेक्षितानि, तेषु ज्ञानेषु प्रमात्वम् अवधारणीयम् इति। तत्र जन्मसहस्रेणापि न कश्चिदर्थः अध्यवसीयेत इति प्रामाण्यमेव उत्सीदेत्। प्रामाण्यस्यैव उत्सादः भवेत्। अथ तथा न उच्यते अर्थक्रियाज्ञानं स्वतः प्रमाणम् इति उच्यते। न, तत्र हेतुज्ञानं यदस्ति तत् स्वतः प्रमाणम् इति यदि वदामि तर्हि को विशेषः इति प्रश्नः। पश्यतु, येन कारणज्ञानेन परामर्शेन इति मन्यताम्, येन परामर्शेन अत्र प्रमात्वम् अवसीयते इत्युच्यते, तस्मिन् परामर्शे प्रमात्वं स्वतः एव अवगम्यते। नाम सा परामर्शः
यदा गृह्यते तदानीं प्रमात्वेनैव गृह्यते। तर्हि तस्मिन् परामर्शे कारणगुण ज्ञान विषयक परामर्शे प्रमात्व निश्चयार्थम अन्यस्य ज्ञानस्य अपेक्षैव नास्ति। अन्यस्य ज्ञानस्य अपेक्षा अस्ति चेदेव तस्मिन् ज्ञाने कथं प्रमात्वम् इति प्रश्नः भवति। तस्मिन् ज्ञाने प्रमात्वं कथं ज्ञायते इति प्रश्नः भवति। अवगम्यते वा चेत् को विशेषः? तत्र तु अस्माभिः स्वतः प्रमाणम् इत्युच्यते। तत्र को विशेषः? तत् ज्ञानं स्वतः प्रमाणं। प्राथमिकं घटज्ञानं जलज्ञानं स्वतः प्रमाणं न। तत्र को विशेषः इति चेत् अव्यभिचारः। व्यभिचारो नास्ति। इदं ज्ञानं प्रमात्वे विचरति। ज्ञानं कदाचिदपि इति चेत् किं ज्ञानं? तत्र हेतुज्ञानं कदाचिदपि अप्रमा न भवति इति वदति चेत् अवगम्यते वा चेत् तत्र वदति यत् यस्मिन् ज्ञाने प्रमात्वं साधनीयं तत् ज्ञानं व्यभिचरति कदाचित्। येन ज्ञानेन प्रमात्वं साध्यते तत् ज्ञानं न व्यभिचरति इति वदति किल भवान्? तद् अयुक्तम्। अर्थक्रिया ज्ञानं वर्तते। अर्थक्रिया ज्ञानं नाम स्वप्ने अर्थक्रिया विज्ञानं वर्तते। स्वप्ने तु पश्यामश्चेत् स्वप्ने वयं तत्र नूतन युक्तिं वदामः सभायां। सर्वं स्वप्ने भवति, लोके तु न भवति। अनन्तरम् उत्थाय पश्यामः किमपि न भवति। तत्र स्वप्ने उदकाहरणं न करोति। स्वप्ने जलज्ञानं जातं। स्वप्ने जलज्ञानं जातं। उदकाहरणं करोति। स्वप्ने उदकाहरणं करोति। स्वप्ने उदकाहरणं करोति। अर्थक्रिया वर्तते। सफलत्वं ज्ञायते। तत्र ज्ञायते वा? सफलत्वं ज्ञायते। इदञ्च सफलत्वज्ञानम् अप्रमादृष्टम्। उदकाहरणं न करोति तथापि सफलम् इति ज्ञायते वा? वस्तुतः उदकाहरणं नास्ति, परन्तु उदकम् आह्रियते। तत्र स्वाप्निकम् उदकाहरणम्। एवञ्च तत्र किं भवति? तत्र अप्रमात्मकमपि अर्थक्रियाज्ञानं वर्तते। अप्रमात्मकमपि अर्थक्रियाज्ञानं भवति। भवति वा न वा? अप्रमात्मकमपि अर्थक्रियाज्ञानं भवति। तर्हि अर्थक्रियाज्ञानं कदाचिदपि अप्रमा न भवति इति भवता उक्तं किल? अयुक्तं। तत्र अप्रमात्मकज्ञानं न भवति अर्थक्रियाज्ञानम् इति भवता उक्तं, तद् अयुक्तम् इति। अवगतं वा इति। अतः अत्र व्यभिचारः भवति, तत्रापि व्यभिचारः भवितुमर्हति। अथ सुखज्ञानमेव अर्थक्रिया, तच्च अव्यभिचार्येव। न हि क्वचिदपि असति सुखे सुखज्ञानमस्ति सत्यमेतत्। अत्र वदति अर्थक्रिया इति शब्दस्य अर्थः। मया किम् उक्तम्? अर्थक्रिया नाम सफलत्वं, फलम्। अर्थक्रियाकारित्वं नाम फलजनकत्वम् इति अर्थवर्णनं मया कृतं। तद् मनसि स्थापयन्तु। इदानीं सः पूर्वपक्षी पृच्छति सुखज्ञानमेव अर्थक्रिया। अर्थक्रिया सुखम् अस्ति इति ज्ञानं। सुखम् अस्ति इति ज्ञानमेव अर्थक्रिया। अवगम्यते वा? सुखम् अस्ति इति ज्ञानमेव अर्थक्रिया। तच्च अव्यभिचार्येव। न हि असति सुखे सुखज्ञानम् अस्ति। तत्र एवं वदन्ति किल सुखज्ञानविषये सुखं तावत् ज्ञानाव्यभिचरितसत्ताकं। सुखं ज्ञानाव्यभिचरितसत्ताकं। सुखम् अस्ति चेत् अवश्यं ज्ञानं भवति। सुखम् अस्ति चेत् यत्र यत्र सुखं तत्र तत्र ज्ञानं भवति। मम सुखम् अस्ति अहं न जानामि इति न। तथैव ज्ञानम् अस्ति चेत् सुखज्ञानम् अस्ति सुखं नास्ति इति न। इति चेत् सत्यं। स्वप्नस्थलेपि सुखज्ञानम् अस्ति। स्वप्नकाले सुखम् अस्ति वा न वा? तत्र स्वप्नेपि कष्टं भवति, दुःखं भवति। स्वप्नेपि सुखं भवति, सर्वं भवति। इति चेत् सत्यमेतत्। न तु तेन पूर्वज्ञानस्य प्रामाण्य अध्यवसानं सम्भवति। अस्तु, तेन ज्ञानेन अर्थक्रियाज्ञानेन स्वाप्निकेन पूर्वज्ञानस्य प्रमात्वम् अध्यवसातुं शक्यते वा? न शक्यते। न शक्यते नाम अर्थक्रियाज्ञानं स्वाप्निकमपि स्वीक्रियते इति भवता उक्तं किल? अहं पृच्छामि, स्वाप्निकेन अर्थक्रियाज्ञानेन भवन्मतरीत्या स्वतः प्रमाणेन, भवदुक्तरीत्या स्वतः प्रमाणेन
ज्ञानस्य प्रमात्वं निरूपयितुं न शक्यते। किमर्थमाचार्य? कथमिति वदामि स्वप्ने जलं दृष्टम्, उदकाहरणमपि ज्ञातम्, अर्थक्रिया ज्ञानं वर्तते। तेन अर्थक्रिया ज्ञानेन उदकज्ञानं प्रमा इति निश्चेतुं शक्यते वा? उदकमेव नास्ति किल स्वप्ने। स्वप्ने उदकमपि नास्ति किल। तत्र अद्वैतसिद्ध्यादौ वदन्ति किल, तत्र स्वप्ने दृष्टो गजः, अनन्तरं गजस्य गजाभावोऽपि भवति स्वप्ने, नायं गजः इति ज्ञानम् उभयथा भवति अत्र। तद्वत् अत्र किं भवति, स्वप्ने उदकं दृष्टम्, उदकज्ञानं जातं, तच्च उदकज्ञानं प्रमा इति, कथं ज्ञातम्? अर्थक्रियाकारित्वज्ञानेन ज्ञातम् इति वक्तव्यं। कथं निश्चेतुं शक्यते? वस्तुतः तद् अप्रमा किल, तद्ज्ञानं स्वाप्नज्ञानम् इति। इदानीं सुखज्ञानम् अर्थक्रिया इत्युक्तं खलु आचार्य? एवं भो, सुखज्ञानं तु भवति, तत्र तु तत्र कापि अनुपत्तिर्नास्ति, परन्तु तदेव सुखज्ञानम् अर्थक्रिया तत्कारित्वम् अस्ति। अतः अर्थक्रियाकारित्वज्ञानं तद् यद् अस्ति स्वप्ने, तत् स्वतः प्रमाणम् इत्युक्तौ। स्वतः प्रमाणेन अर्थक्रियाकारित्वज्ञानेन प्रमात्वनिश्चयः भवति इति किल भवतां सिद्धान्तः। तर्हि तत्र प्रमात्वनिश्चयः भवतु। वस्तुतः अत्र प्रमात्वं नास्ति किल। उदकज्ञाने प्रमात्वमस्ति वा? नास्ति। ग्रन्थकारः वदति, म्यूट् करो, अप्रमाणेनापि प्रियासङ्गमविज्ञानेन स्वप्नावस्थायां सुखदर्शनात् वदति। उदाहरणान्तरं वदति, प्रियासङ्गमविज्ञानम् अप्रमा वर्तते, मया उदकज्ञानम् इत्युक्तं, स्वप्नावस्थायां सुखदर्शनं वर्तते, सुखदर्शनात्। तस्मात् स्वतः प्रामाण्यं प्राप्तम् अर्थ अन्यथात्व कारणदोष ज्ञानाभ्याम् अपोद्यते इति उच्यते। सर्वेषां ज्ञानानां स्वतः प्रामाण्यं तत्र प्राप्तं नाम किं भवति, ज्ञातम् इत्येव अर्थः। एवञ्च शब्देन आप्तपुरुष संस्पर्शकृतत्वात् दोषाणां, शब्दे अनाप्तपुरुष संस्पर्शकृतत्वात् दोषाणाम् अपौरुषेये वेदे तदभावात् साक्षाच्च अर्थान्यथात्वज्ञानाभावात् उभयमपि नास्ति। तत्र आप्तपुरुष संस्पर्शकृतत्वात् दोषाणाम् अनाप्त संस्पर्शकृतत्वात् दोषाणाम् अपौरुषेये वेदे अनाप्त संस्पर्शः नास्ति, दोषाः अपि न सन्ति। न बाधकप्रत्ययः भवति किल इति चेत् साक्षात् अर्थ अन्यथात्वज्ञानमपि नास्ति। यस्य च दुष्टं करणं यत्र च मिथ्येति प्रत्ययः स एव असमीचीनः प्रत्ययो नान्यः। भाष्यं, दुष्टं करणं नास्ति, शब्दः करणं, वेदः शब्दः करणं, तत्र दोषः नास्ति, दुष्टं करणं नास्ति। यत्र वा मिथ्येति प्रत्ययः, मिथ्या इति प्रत्ययः नास्ति, इदं ज्ञानं मिथ्या, नेदं रजतम् इति ज्ञानम् इत्यादिकं यत्र भवति स एव असमीचीनः प्रत्ययः नान्यः इति उक्तरीत्या तत्र ज्ञान अपोदितं किं भवति, अपोदितं प्रामाण्यं भवति। अपोदितम् इति पाठः अनपोदितं प्रामाण्यस्य अपवादः नास्ति। साक्षाच्च अर्थ अन्यथात्वज्ञानाभावात् अनपोदितं प्रामाण्यं भवति। अपवादरहितं प्रामाण्यं, शुद्धं प्रामाण्यं वेदे भवति। पौरुषेय वचनानि तु पुरुषबुद्धिप्रभवत्वात्, पुरुषबुद्धिप्रभवानि तानि वचनानि भ्रान्त्या विप्रलिप्सया वा प्रयुक्तानि मूलदोषेण दुष्टत्वात् अयथार्थानि भवन्ति इति वैषम्यम्। इदं स्पष्टं किल। भ्रान्तिर्भवति, विप्रलिप्सा भवति, वञ्चनेच्छा, अनन्तरं मूलदोषेण दुष्टत्वात् अयथार्थानि भवन्ति इति वैषम्यम्। इतः तत्र कश्चन अंशः मया वक्तव्यः वर्तते। प्रामाण्यं स्वतो गृह्यते इत्यस्य अर्थः कः? भवन्तः
भवत्सु बहवः जानन्ति यदि केषाञ्चित् क्लेशः अस्ति वदामि ज्ञानम् उत्पत्तौ स्वतः प्रमाणम् इत्यस्य अर्थः कः इति चेत् ज्ञानस्य सामान्यतः कारणानि अपेक्षितानि ज्ञानस्य उत्पत्तौ यानि कारणानि अपेक्षितानि तानि कारणानि विहाय अतिरिक्तं कारणं नापेक्ष्यते ज्ञानस्य सामान्य कारणैरेव ज्ञानं यदा जायते प्रमात्मकं जायते चेत् उत्पत्तौ स्वतस्तु ज्ञानस्य यानि कारणानि सामान्य कारणानि तैरेव कारणैः जायमानं ज्ञानं प्रमा जायते चेत् उत्पत्तौ स्वतस्तु उत्पत्तौ परतस्त्वं नाम ज्ञानस्य यानि सामान्य कारणानि तानि कारणदोषश्च कारणगुणश्च गुणश्च गुणस्तावत् सामान्य कारणं न गुणश्च यदि तत्र युक्तानि भवन्ति तथा सत्येव जायमानं ज्ञानं प्रमा भवति इति नैयायिकवादः उत्पत्तौ परतस्त्वं नाम सामान्य ज्ञानस्य सामान्य कारणानि यानि तानि अपेक्षया अन्यस्य कारणस्य अपेक्षाया वर्तते उत्पत्तौ परतस्त्वम् अनपेक्षा उत्पत्तौ स्वतस्त्वम् एवं ज्ञप्तौ स्वतस्त्वं नाम ज्ञानं यदा गृह्यते ज्ञानं यदा ज्ञायते यदा गृह्यते तदानीं ज्ञानस्य ज्ञानत्वं गृह्यते किल तद्वत् प्रमात्वमपि गृह्यते इदं तावत् ज्ञप्तौ स्वतस्त्वं ज्ञानं यदा गृह्यते तदानीं तत्र वर्तमान ज्ञानत्वं यदा गृह्यते यथा गृह्यते तद्वत् तत्र वर्तमानं प्रमात्वमपि गृह्यते तदर्थम् अन्यापेक्षा नास्ति इदमेव ज्ञप्तौ स्वतस्त्वं ज्ञप्तौ परतस्त्वं नाम ज्ञानं गृह्यते चेत् अवश्यं ज्ञाने वर्तमानं प्रमात्वं ग्राह्यमिति निर्बन्धो नास्ति ज्ञानं गृह्यतां ज्ञाने वर्तमानं ज्ञानत्वं गृह्यतां परन्तु प्रमात्वमपि तत्र ग्राह्यं चेत् कारणगुणज्ञानम् अर्थक्रियाकारित्वज्ञानं संवादज्ञानम् इति ज्ञानान्तरेण इदं प्रमात्वम् अनुमातव्यम् इति वर्तते किल सः पक्षः प्रमात्वस्य परतो ग्राह्यत्वपक्षः अलं वा एतावदस्तु अहं